ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र सन्धिप्रकरणं पठन्तः स्मः। सन्धिप्रकरणे अपि विसर्गसन्धिः तत्र अस्माभिः पठ्यमानः वर्तते। अस्य विसर्गसन्धेः तत्र तृतीयः पाठः गतपाठः अस्माकं क्रमे प्रवृत्तः। तस्मिन् पाठे नमस्पुरुषोर्गत्योः इति सूत्रम् अस्माभिः पठितम्। तदिदं सूत्रम् अष्टमाध्यायस्य तृतीयपादस्य 40 सूत्रं, यस्य च गतिसंज्ञयोः अनयोः विसर्गस्य सः भवति कुप्वोः परयोः इति अर्थः भवति। तत्र नमस्करोति पुरस्करोति इति रूपद्वयम् अस्माभिः साधितम्। तत्र नमस् इत्यस्य साक्षात् प्रभृतीनि च इत्यनेन सूत्रेण विकल्पेन गतिसंज्ञा अस्माभिः दृष्टा। यस्मिन् पक्षे तावत् गतिसंज्ञा भवति तस्मिन् पक्षे अस्माभिः तत्र सत्त्वं विहितं तेन नमस्पुरुषोर्गत्योः इत्यनेन। यस्मिन् पक्षे तावत् गतिसंज्ञा न भवति तत्र तु विसर्गः उपद्मानीयश्च जिह्वामूलीयश्च प्रवर्तते। अतः तत्र नमः करोति इति उदाहरणद्वयं भवति। पुरस् इत्यस्य तु पुरोव्ययम् इत्यनेन नित्या एव गतिसंज्ञा, अतः पुरस्करोति इति एकं सकारयुक्तमेव उदाहरणं भवति, यस्य च सकारस्य स्थाने अस्माभिः विसर्गस्य स्थाने अस्माभिः सत्त्वं क्रियते। ततश्च पुरस्करोति इति रूपं साधितं। पुरः प्रवेष्टव्या इत्यत्र तु तत्र पुर् इति शब्दस्य द्वितीयाविभक्तेः बहुवचनं भवति। तन्न अव्ययम् इति कृत्वा तस्य विसर्गस्यापि पकारे परतः तस्य विसर्गस्य पकारे परतः सत्त्वं न भवति, अपि तु विसर्ग एव भवति इत्यर्थः। एवं किल? अतः किञ्च तत्र पक्षे उपद्मानीयः अपि चिन्तयितुं शक्यते। ततः परम् अस्माभिः सूत्रम् आरब्धम् इदुदुपधस्य च प्रत्ययस्य तस्य इकारोकारोपधस्य अप्रत्ययस्य विसर्गस्य षः स्यात् कुप्वोः परयोः इति अर्थः अस्माभिः तत्र दृष्टः। तत्र अप्रत्ययस्य इत्यस्य विशिष्टः अर्थः दृष्टः, प्रत्ययावयवभिन्नस्य इति, न तु प्रत्ययभिन्नस्य इति तस्य अर्थः भवति। तत्रापि प्रत्ययभिन्नस्य इति एवं यदि अर्थः स्वीकृतः स्यात् तर्हि कविभिः कृतम् इत्यादौ षत्वं स्यात्। कथं स्यात् तद्विचारितमेव। अतः इत्यादावपि षत्वं न स्यात्, तदर्थं प्रत्ययावयवभिन्नस्य इति तत्र उच्यते। तथा सूत्रार्थे क्रियमाणे तु नाम अप्रत्ययस्य इत्यस्य तथा अर्थे गृहीते तु सर्वापि मर्यादा रक्षिता भवति इति अस्माभिः एतावान् विषयः पठितः। ततः परम् अग्रेपि अस्माभिः तत्र विशेषाः केचन पठिताः। भाष्यमते इदुद्भ्यामप्रत्ययस्य इत्यतावदेव यदि सूत्रमुच्यते तदापि तत्र हानिर्नास्ति, अपेक्षितानि रूपाणि सिद्ध्यन्ति, अनिष्टानि च न प्रसूयन्ते। ततः क्रमशः इदुदुबधस्य उदुदुबधस्य च उदाहरणानि तत्र दृष्टानि। निष्प्रत्यूहम् आविष्कृतं दुष्कृतम् इति इमानि। तत्र दुष्कृतम् इत्यत्र विशिष्टः भाष्योक्तः सिद्धान्तः अपि ज्ञातः। नाम इदुदुबधस्य इत्यस्य तत्रैव प्रवृत्तिः भवति यत्र इदुदुपधः कश्चन सकारः भवति इति। दुर् इति तु नाम दुर् इत्यत्र विद्यमानः अन्त्यः
यः न दुर् इत्यत्र उदुबुधः यः अस्ति सः सकारः न, सः रेफः। अतः सकारस्य इदुदुबधत्वे सत्येव तत्र षत्वं भवति। अतः दुस् इति स्वीकारे दुष्कृतम् इति भवति, दुर् इति स्वीकारे तु षत्वं न भवति इति भाष्यसम्मतपक्षान्तरम् आदाय अस्माभिः कश्चन सिद्धान्तः तत्र दृष्टः। एतावत् पठनानन्तरम् अस्माभिः अप्रत्ययस्य किम्, अग्निः करोति, वायुः करोति इत्यादीनि प्रत्युदाहरणानि अपि दृष्टानि। तत्र अग्निः वायुः इत्यत्र वयं पश्यामः यत् प्रत्ययावयवभिन्नः नास्ति विसर्गः। अयं तु प्रत्ययावयवरूपः अथवा प्रत्ययावयवभूतः एव अस्ति विसर्गः। अतः अस्य विसर्गस्य षत्वं न भवति। अग्निः करोति, वायुः करोति इति विसर्गयुक्तं रूपं वा जिह्वामूलीययुक्तं रूपं वा एव अत्र भवति। तत्र च विशिष्टां काञ्चित् शङ्काम् उद्भाव्य, नाम अयं तु प्रत्ययः अत्र एकः एव भवति, तर्हि सः स्वस्य अवयवः कथं भवति? नाम विसर्गरूपः प्रत्ययः, यथा सु इति एकस्मादेव वर्णात् खलु लब्धः एषः, सु इत्यस्य स् इत्येव अवशिष्यते इति चेत् तत्र उच्यते व्यपदेशिवद्भावेन अयं विसर्गः स्वस्य एव अवयवभूतः सम्पद्यते। तस्मात् अप्रत्ययस्य इत्यस्य वयं प्रत्ययावयवभिन्नस्य इति अर्थं यं जानीमः तस्य अर्थस्य प्रकृते उपस्थितिर्जायते। तेन अग्निः करोति, वायुः करोति इत्यादिषु प्रयोगेषु षत्वात् वयं रक्षिताः भवामः, अथवा एतौ प्रयोगौ सुष्ठुतया अन्वाख्यातौ भवतः। एवं खलु? एवञ्च ततः नाम तदेव गतपाठस्य अन्तिमा पङ्क्तिः इत्थम् आसीत्, विसर्गस्य व्यपदेशिवद्भावेन प्रत्ययावयवत्वादिति भावः इति। एतावान् विषयः अस्माभिः गते पाठे श्रुतः। अयञ्च विसर्गसन्धिप्रकरणस्य तृतीयः पाठः सम्पन्नः। अधुना तावत् विसर्गसन्धिप्रकरणस्यास्य चतुर्थः पाठः भवत्यार्थः। तस्मिन् चतुर्थे पाठे विशिष्टाः केचन विचाराः अग्रे करिष्यन्ते। अग्रे सिद्धान्तः एव एकः अस्ति पठ्यमानः, एकादेशशास्त्रनिमित्तकस्य नषत्वम् इति। परन्तु तस्य सिद्धान्तस्य अवगमनाय तत्र काचित् या अवतरणिका उच्यमाना वर्तते ग्रन्थकर्त्रा, सा अवतरणिका अस्माभिः अत्र भवति अवगन्तव्या। आदौ तु अग्रे विचारः कः, तस्मिन् विचारे प्रवेशः मुख्यं कार्यं। प्रवेशानन्तरं तत्र कः पूर्वपक्षः सम्भवति अथवा के पूर्वपक्षाः सम्भवन्ति तेषां सर्वेषामपि युगपच्चिन्तनं कृत्वा पूर्वपक्षिणः आक्षेपस्य बुद्धौ स्पष्टतया बोधः, ततः परं तस्य उत्तरपक्षत्वेन समाधानम्। एषा शास्त्रपरिपाटी काचित् भवति, वयं जानीमः। अतः प्रकृतेपि तथैव। इदानीम् अग्रे उच्यते कश्चन अतीव विशिष्टः विचारः, परन्तु अतीव सरलः विचारः, परन्तु ध्यानेन यदि श्रोष्यते तर्हि, ध्यानेन यदि न श्रूयते तर्हि तु इको यणचि अपि नावगम्यते। इकः स्थाने यण् स्यादचिति एतावदपि नावगम्यते। ध्यानेन श्रूयते यदि तर्हि ध्यानेन शृण्वन्ति ये ते एव, अथवा श्रुतवन्तः ये ते एव महतां शास्त्राणां लोकोपकारकाणां रचयितारः अभूवन्। अतः कुतो वा न वयं ध्यानेन श्रुत्वा अवगन्तुं शक्नुयाम? समीचीनम्।
इति चेत् प्रकृते प्रवेष्टव्यम् अग्रिमे विचारे कथयति व्याख्याता। ननु मातृशब्दात् पञ्चम्येकवचनं ङसिः। इदानीम् अस्माभिः मातुः इति रूपस्य तत्र सिद्धिः कर्तव्या वर्तते। मूले प्रयोगः श्रूयते, तत्र पश्यन्तु, उपरि पश्यन्तु। मातुः कृपा। प्रकृते कृपा इत्यत्र यः ककारः अस्ति तेनैव प्रयोजनं, परन्तु मुख्यं प्रयोजनं तु मातुः इत्यस्मिन् रूपे वर्तते। अतः इदानीं यदि अग्रिमः विचारः सम्यक् अवगन्तव्यः तर्हि मातुः इत्यस्य रूपसिद्धिः अस्माभिः सम्यक् अवगन्तव्या। तदर्थं टिप्पणीपुस्तिका ग्राह्या। तत्र मातुः इत्यस्य रूपसिद्धिः यथा ग्रन्थकारः वदन्नस्ति तं श्रुत्वा लेखनीया। सम्यक् तत्र उच्यते, ननु मातृशब्दात् पञ्चम्येकवचनं ङसि। माता इत्यत्र मूलशब्दः कः? मातृ ऋकारान्तः। अतः लेखनीयं टिप्पणीपुस्तिकायां मातृ ङसि। सु औजस् इति प्रथमा, अमौक्षस् द्वितीया, ताभ्यां भिस् तृतीया, ङेभ्यां भ्यस् चतुर्थी, ङसिभ्यां भ्यस्, ङसिभ्यां भ्यस् इति पञ्चमी। प्रकृतेपि एकवचनं यद् वर्तते ङसि, तेन अस्माकं प्रयोजनम् अस्ति। ङसि इत्यस्य इकारः गच्छति इति संज्ञत्वात् वा उच्चारणार्थत्वात् वा अग्रे ज्ञास्यते। ङकारोऽपि गच्छति इति संज्ञत्वात्, अर्थात् तस्य लोपः भवति। ततः अस् एतावदेव तस्य अवशिष्यते। अतः मातृ अस् इति अस्माकं सविधे स्थितिः लभ्यते। मातृ अस् इत्यवस्थायां तत्र अग्रिमं कार्यं किं कर्तव्यं तद् वदति। सूत्रमस्ति एकं, किं? ऋत् उत्। तेन किं क्रियते तद् अत्रैव कथयन्नस्ति। ऋकारस्य अकारस्य च उकारः एकादेशः इति। भवद्भिः स्थितिः लिखिता खलु? का? मातृ अस्। तत्र यः ऋ वर्णः वर्तते कस्मात् परतः वर्तते? तकारात् परे वर्तते। अकारः क्व वर्तते? अस् इत्यस्य आरम्भे वर्तते अ इति। अतः अनयोः ऋकार अकारयोः स्थाने, ऋकाराकारयोः स्थाने कश्चन एकादेशः भवति। स च एकादेशः उ इति भवति। उभयोः स्थाने उ इति ह्रस्व उ रूपः एकादेशः भवति। स च अण्। सः अण् अस्ति इति, नाम उ इति अणि आगच्छति, अण् अस्ति इति कृत्वा उरण् रपरः। उः स्थाने अण्, रपरः सन् प्रवर्तते। उः स्थाने अर्थात् ऋ वर्णस्य स्थाने। ऋ इत्यस्य शब्दस्य षष्ठीविभक्तेः एकवचने उ इति भवति खलु। अतः ऋ इति वर्णस्य स्थाने, प्रकृते तु एकस्य एव स्थाने न, उभयोः स्थाने प्रवर्तते। कः? उ इति आदेशः। कुतः? यतः एकः पूर्वपरयोः इति इत्यस्मिन् अधिकारे इदं सूत्रं पठितं षाष्ठे, अर्थात् षष्ठाध्याये अथवा षष्ठाध्याये, षाष्ठम् इदं सूत्रम्। अस्तु, तर्हि ऋ उ अनयोः स्थाने यः उ इति आदेशः सः रपरः सन् प्रवर्तते उरण् रपरः इत्यनेन सूत्रेण। अत एव अग्रे कथयति रपरत्वम् इति।
तत्र रपरसन् यदा अयम् आदेशः प्रवर्तते तदा उ इति एतावदेव न उर् इति, नाम रेफं स्वीकृत्य सः आदेशः अत्र प्रवृत्तः भवति, उर् इति आयाति। तर्हि का स्थितिः जायते? मात् उर् स् अवगम्यते खलु? विलिख्य पश्यन्तः सन्ति चेत् सर्वापि स्पष्टता भवति। तर्हि किमुच्यते? मातुर् स् इति स्थिते इत्युच्यते। अग्रिमा का प्रक्रिया वर्तते? रात्सस्य इति सलोपः एकं सूत्रम् अग्रे पठिष्यते। रात्सस्य न रेफात् परतः विद्यमानस्य सकारस्य लोपः भवति इति तेन उच्यते। अतः मातुर् स इत्यत्रापि तादृशी स्थितिः अस्माकं कृते लब्धा वर्तते। रात् अर्थात् रेफात् परतः यः सकारः वर्तते तस्य लोपः भवति। लुप्तः सकारः नाम ङसि इत्यस्य यः अस् तस्य यः स अस्माकं सविधे एषः लब्धः आसीत् तस्य लोपः जातः। किमवशिष्टं? मातुर् इति अवशिष्टं। कथयति? तर्हि मातुर् कृपा इति खलु स्थितिः। तत्र मातुर् इत्यत्र यः रेफः तस्य रेफस्य विसर्गः भवति। केन? खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण किं लभ्यते? मातुः कृपा इति लभ्यते। एवं किल? अग्रे कथयति? मातुः कृपा इत्यत्र षत्वं स्यात्। एवं किल? अत्र षत्वं स्यात्। कुतः? केन? इदुदुपधस्य च प्रत्ययस्य इत्यनेन। कथं? तत्र युक्तिः उच्यते अग्रे। उर् इति एकादेशस्य पूर्वान्तवद्भावेन अन्तादिवच्च इति सूत्रं स्मर्तव्यम् अधुना इति बुद्धौ स्थापयन्तु। किमुच्यते? योऽयमेकादेशः स पूर्वस्य अन्तवत् स्यात् परस्य आदिवत् स्यात् तत् सप्रयोजनकम् अस्माभिः पूर्वं चिन्तितं चर्चितं च वर्तते। समीचीनं। तर्हि तत्र उच्यते उर् इति एकादेशस्य पूर्वान्तत्वेन पूर्वः कः? मातृशब्दे विद्यमानः ऋवर्णः। परः कः? अस्य इत्यत्र विद्यमानः अ इति वर्णः। तत्रापि सकारस्य लोपं वयं कृतवन्तः स्मः। अ इत्येव तत्र अवशिष्यते। एवं किल? तर्हि नाम पूर्वान्तत्वेन अप्रत्ययतया यदि अन्तादिवच्च इत्यनेन सूत्रेण प्रकृते योऽयमेकादेशः स पूर्वस्य अन्तवत् स्यात् अर्थात् मातृ इत्यस्य यः ऋवर्णः वर्तते तस्य अन्तवत् स्यात् नाम ऋवत् स्यात् इति यदि उच्येत तर्हि प्रकृते यः एकादेशः कः? उर्। प्रकृते एषः उर् इति तस्य अन्तवत् जातः यस्य पदत्वं नास्ति अथवा प्रत्ययत्वं नास्ति। मातृ इत्यस्य प्रत्ययत्वमस्ति वा? न खलु। प्रत्ययत्वं तु कस्य आसीत्? ङस् इत्यस्य आसीत्। ङसः यः अस् अवशिष्टः तस्य प्रत्ययत्वम् आसीत् वा न वा? मातृ इत्यस्य प्रत्ययत्वं नास्ति। तत्तु अङ्गम् अथवा प्रकृतिः अथवा शब्दः। एवं किल? यस्मात् प्रत्ययः विधीयते तस्य अङ्गं प्रकृतिः अथवा प्रातिपदिकम् अथवा शब्दस्वरूपम् इति एभिः शब्दैः व्यवहारः भवति। सः न प्रत्ययः। यस्तु प्रत्ययः आसीत् असः अ सकारस्य लोपः जातः। सः तु तस्य तु एकादेशे विलयः जातः।
ऋतु उत् इत्यनेन। स च एकादेशः पूर्वस्य अन्तवत् क्रियते तर्हि तु यत्किञ्चित् अवशिष्टस्य प्रत्ययस्य अ इत्यस्यापि प्रत्ययत्वं समाप्तम्। कुतः? यतः ऋवत् जातः एषः कः? उर् इति एकादेशः। तर्हि इदानीं प्रत्ययत्वं नास्ति। तर्हि मातुर् इत्यस्य यः विसर्गः सः विसर्गः अप्रत्ययः सम्पन्नः। कुतः? पूर्वान्तवद्भावेन तस्य प्रत्ययत्वम् इदानीं नास्ति। अतः तस्य षत्वं स्यात्। तदेव व्याख्यात्र उक्तं मातुः कृपा इत्यत्र षत्वं स्यात्। कुतः? उर् इति एकादेशस्य पूर्वान्तत्वेन अप्रत्ययतया तदवयव रेफस्थानिकविसर्गस्य प्रत्ययावयवत्वाभावात् इति। प्रत्ययावयवत्वं तस्य नास्ति। अतः एवं खलु। एवं किल। अतः अत्र षत्वं स्यात्। षत्वं यदि स्यात् तर्हि तु मातुष्कृपा इति अनिष्टं रूपं स्यात्। नायं प्रयोगः इष्टः। मातुष्कृपा इति षत्वयुक्तं रूपं नेष्टं। मातुः कृपा इति वा मातुः कृपा इति वा प्रयोगः अपेक्षितः। मातुष्कृपा इति प्रयोगस्तु अनिष्टः प्रयोगः। समीचीनम्। तर्हि इदानीम् अहम् इतः अग्रे व्याख्यायां यः भागः उक्तः वर्तते ततः पूर्वम् इदानीं भवतां कृते अत्र मूलं बोधयामि। यतः व्याख्यायां केचन एतत् सम्बद्धाः अन्येपि विचाराः आसन्। एतावता व्याख्याम् आदाय मया पूर्वपक्षः उपस्थापितः। सः भवद्भिः अवगतोऽपि स्यात्, परन्तु अत्रैव वयं समाधानमपि अवगच्छामः। मूलस्य सामान्येन अत्रैव समन्वयनं कुर्मः, ततः परं व्याख्यायां प्रवेक्ष्यामः। यतः व्याख्यायाम् इतोपि अन्यविचाराः अपि सन्ति। अतः समीचीनम्। तर्हि षत्वं स्यात् इति आपत्तिः। तर्हि तत्र उच्यते वार्तिकं कथमस्ति? एकादेशशास्त्रनिमित्तकस्य न षत्वं कस्कादिषु भ्रातुष्पुत्रशब्दपाठात् इति। कोऽर्थः? वार्तिकस्य अर्थं वदामि। एकादेशशास्त्रनिमित्तकस्य न षत्वं नाम एकादेशशास्त्रनिमित्तकः यः विसर्गः तस्य विसर्गस्य षत्वं न भवति। आदौ एतावन्तमेव वार्तिकस्य भागं द्रक्ष्यामः। यद्यपि मूले तत्र वक्ष्यते, अत्र व्याख्यात्रापि वक्ष्यते, परन्तु सरलतया अत्रैव वक्ष्यामः। एकादेशशास्त्रनिमित्तकस्य तत्र एकादेशः इत्यस्य अर्थः तु ज्ञायते। एकश्चासौ आदेशश्च एकादेशः, पूर्वपरयोः स्थाने यः भवति। एकः पूर्वपरयोः इत्यनेन यः भवति एकादेशः। एकादेशञ्चैतत् शास्त्रञ्च, एकादेशशास्त्रम् अथवा एकादेशाख्यं यत् शास्त्रं तद् एकादेशशास्त्रम्। तत् किं? ऋतु उत् इति, अथवा आदुगुणः, वृद्धिरेचि इत्यादयः सर्वेपि इत्यादीनि सर्वाणि अपि इमानि एकादेशशास्त्राणि एव सन्ति। नाम एकादेशः यैः शास्त्रैः क्रियते तानि शास्त्राणि एकादेशशास्त्राणि भवन्ति। एवं खलु? तर्हि उच्यते एकादेशशास्त्रनिमित्तकस्य, एकादेशशास्त्रं निमित्तम् अस्ति यस्य विसर्गस्य, सः विसर्गः एकादेशशास्त्रनिमित्तकः विसर्गः। तस्य एकादेशशास्त्रनिमित्तकस्य
एवं रीत्या अत्र विग्रहः कर्तव्यः। एवं खलु। तर्हि पश्यन्तु, नाम इतोपि सरलतया अत्र यदि अर्थं कथयामि तर्हि यः विसर्गः कयोश्चित् द्वयोः वर्णयोः स्थाने एकादेशविधानानन्तरम् उत्पन्नः भवति, तादृशस्य विसर्गस्य षत्वं नैव भवति। प्रकृते अस्माभिः दृष्टं, प्रकृते द्वयोः वर्णयोः स्थाने एकादेशविधानानन्तरं विसर्गः उत्पन्नः वर्तते, एवं खलु वा न वा? मातृ इत्यत्र विद्यमानः ऋवर्णः, अस् इत्यत्र विद्यमानः अवर्णः, अनयोः ऋकाराकारयोः स्थाने उ इति एकादेशः कृतः, सचरपरसन् प्रवृत्तः, तस्य च विसर्गः कृतः। तर्हि एषः विसर्गः एकादेशनिमित्तकः वर्तते, एकादेशशास्त्रनिमित्तकः वर्तते, एकादेशशास्त्रं निमित्तम् अर्थात् कारणं वर्तते यस्य विसर्गस्य उत्पत्तौ, तादृशस्य विसर्गस्य षत्वं न भवति इति वार्तिकस्य एतावता भागेन उच्यते। तर्हि अत्र तथैव अस्ति खलु, मातुर् प्रकृते पूर्वान्तवद्भावेन रेफः अन्ते लभ्यते, तस्य सस्यरुत्तविसर्ग इत्यनेन विसर्गत्वं क्रियते। पूर्वान्तवद्भावेन तस्य प्रत्ययत्वमपि नास्ति, प्रत्ययत्वं नास्ति अपि अतः तस्य इदुदुबधस्य च प्रत्ययस्य इत्यनेन षत्वं प्राप्तं भवति। परन्तु प्रकृतवार्तिकेन उच्यते यत् एकादेशशास्त्रस्य कारणात् यः विसर्गः, नाम एकादेशशास्त्रस्य प्रवृत्त्या यः विसर्गः लब्धः भवति, तादृशविसर्गस्य सतः अप्रत्ययस्यापि, अर्थात् अप्रत्ययस्यापि प्रत्ययभिन्नस्यापि इदुदुबधस्य इत्यनेन षत्वं न भवति इति। अतः मातुः कृपा इत्यत्र षत्वं न भवति, वार्तिकारम्भसामर्थ्यात् षत्वं न भवति, एवं किल। मातुः कृपा इति एतावदेव रूपं लभ्यते। स्पष्टम्? इदानीं तत्र उच्यते, पूर्वपक्षी पुनः पृच्छति, किं भोः वार्तिककारमहोदय, इदं भवतः स्वतन्त्रं व्याख्यानं वा अथवा अत्र काचित् युक्तिः वा विनिगमकं वा? नाम एकादेशशास्त्रनिमित्तकस्य न षत्वम् इति भवता उच्यते, तत्र किमपि प्रमाणम् अस्ति वा इत्येतत् वार्तिकस्य लेखकः एव अत्र आक्षिप्यते। किं प्रमाणम्? यद्यपि अस्मदादीनां कृते तु वार्तिकस्य वचनम् अपि, वार्तिककारस्य वचनमपि प्रमाणमेव, वयं नेत्रे निमील्य स्वीकुर्मः। परन्तु वार्तिककाले वार्तिककारस्य काले एव विद्यमानः कश्चन पूर्वपक्षी अस्ति, सः एव तम् आक्षिपते। किं भोः, किं प्रमाणमत्र भवता एवमुच्यते? तर्हि तेन तत्र युक्तिः दर्श्यते। भोः, तत्र युक्तिः वर्तते, एतद् मया एवं न उच्यते, मनसा परिकल्प्य न उच्यते, एवं किल। तत्र काचित् युक्तिः वर्तते, तां युक्तिं भवान् शृणोति चेत् स्वयमेव भवता ज्ञातं भविष्यति यत् एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति इति। सा च युक्तिः, नाम इदं मम स्वतन्त्रं वचनं नास्ति इति वार्तिकस्य लेखकः कथयति। इदं मम स्वतन्त्रं वचनं नास्ति, परन्तु इदं नाम अयं नियमः, एष सिद्धान्तः स्वयं सूत्रकारेण एव अस्माकं कृते ज्ञापितः वर्तते इति उच्यते तेन। एवं खलु? एवं तर्हि तत्र कथ्यते यत्
तत्र प्रामाण्यं ददाति सः। तत्र वार्तिकस्य अग्रिमं भागं पश्यन्तु। कस्कादिषु भ्रातुष्पुत्रशब्दस्य पाठात् इति इत्युच्यते। नाम कस्कादिगणः पठितः भवता? सम्यक्। कस्कादिषु च येषु इणः उत्तरस्य विसर्गस्य षत्वं तद्भिन्नस्य परः विद्यमानस्य तु सत्वम् इति खलु तस्य अर्थः पठितः अस्माभिः। कांस्कान्, सर्पिष्कुण्डिका, कस्कः इत्यादीनि रूपाणि साधितानि वा न वा? तत्र एकः शब्दः पठितः। कः शब्दः? भ्रातुष्पुत्रः इति शब्दः पठितः। एवं खलु? तर्हि भ्रातुष्पुत्रः इति कस्कादिगणे यः शब्दः पठितः तेनैव ज्ञायते भोः यत् प्रकृते एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति इति। एवं वा? पूर्वपक्षी कथयति। तथा वा? कथं तथा वदति भवान्? यत् आचार्येण पाणिनिना कस्कादिगणे भ्रातुष्पुत्रः इति पाठः पठितः, तत्र तस्य पाठस्य निवेशनेन एव इदं ज्ञायते यत् एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति, अतः मातुः कृपा इत्यत्रापि षत्वं न भवति। तथा चेत् सः भ्रातुष्पुत्रः इत्यत्रापि षत्वं कथं करोति इति पूर्वपक्षी पुनः तस्य कृते तम् आक्षिपति, सिद्धान्तिनम् आक्षिपति। यथा मातुः इति प्रयोगः सिद्ध्यति तद्वत् भ्रातुः इत्यपि सिद्ध्यति। तत्रापि एकादेशः एवमेव जातः वर्तते। पश्यन्तु, लिखन्तु तस्यापि रूपसिद्धिं। भ्रातृ इति शब्दः ङसि प्रत्ययः अथवा ङस् षष्ठ्यन्तं वा स्थापयन्तु। षष्ठ्यन्तं वा स्थापयन्तु, पञ्चम्यन्तं वा स्थापयन्तु, चिन्ता नास्ति। यतः पञ्चम्यां षष्ठ्यां वा रूपं समानमेव भवति। मातुः इति वा मातुः इति पञ्चमी वा मातुः इति षष्ठी वा, भ्रातुः इति पञ्चमी वा भ्रातुः इति षष्ठी वा, समानः एव विषयः। तर्हि भ्रातृ अस्, ङसः अपि अस् अवशिष्यते, ङसि इत्यस्यापि अस् इत्येव अवशिष्यते। अतः भ्रातृ अस्। ऋतु उत्, तत्र ऋ अ इत्यनयोः द्वयोः स्थाने एकादेशः उ इति स च रपरस्सन्। का स्थितिः जाता? भ्रात् उर् स। भ्रात उर् स इत्यवस्थायां रात्सस्य इत्यनेन सकारस्य लोपः। भ्रातुर् इत्यत्र इदानीं योऽयमेकादेशः सः पूर्वस्य अन्तवत् स्यात्। अर्थात् भ्रातृ इत्यस्य यः ऋ वर्णः, नाम एकादेशयोः यौ द्वौ स्थानिवर्णौ आसन्, तेषु एकः ऋवर्णः पूर्वः तस्य अन्तवत् सञ्जातः। तर्हि सः यः पूर्वः सः न प्रत्ययः, सः तु अप्रत्ययः। अप्रत्ययश्चेत् अप्रत्ययभूतः एषः रेफः अत्र लब्धः भवति। तस्य च विसर्गः यः लब्धः वर्तते खरवसानयोर्विसर्जनीयः इत्यनेन तस्य षत्वं स्यात् वा न वा? तर्हि भ्रातुष्पुत्र, क्षन्तव्यः, तस्य षत्वं भवति एव खलु? केन? इदुत्पदस्य च प्रत्ययस्य इत्यनेन। तर्हि भ्रातुष्पुत्र इति रूपं तत्रापि कथं? कुतः? अधुनैव भवता उक्तं खलु एकादेशशास्त्रनिमित्तकस्य न षत्वं, नाम एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति। तर्हि तत्रापि यत् षत्वं प्राप्तं तत् कथं वार्यते? किम् एषः नियमः तत्र न प्रवर्तते वा? कः? एकादेशशास्त्रनिमित्तकस्य न षत्वं। तर्हि यथा मातुः कृपा इत्यत्र भवान् कथयति एकादेशशास्त्रनिमित्तकः विसर्गः, तस्य षत्वं न भवति, तद्वत् भ्रातुः पुत्रः इत्यत्रापि एकादेशशास्त्रनिमित्तकः एव खलु लब्धः वर्तते विसर्गः, तस्यापि षत्वं न भवेत्। कथं भ्रातुष्पुत्र इति शब्दः अथवा इति पदं तत्र कस्कादिगणे पठ्यते आचार्येण पाणिनिना?
वा न वा इति तत्र आक्षिप्यते। तर्हि इदानीं युक्तिः आश्रियते सिद्धान्तिना, तस्य च समाधानं क्रियते। किमुच्यते? तत्र उच्यते, भोः मित्रमणे, सत्यम् एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति इत्येव सत्यं, परन्तु एकं स्थलं त्यक्त्वा न भवति। तत् स्थलं किं? भ्रातुष्पुत्रः इति। अवगम्यते? भ्रातुष्पुत्रः इति तत् स्थलं। नाम भ्रातुष्पुत्र इति शब्दे एकादेशशास्त्रनिमित्तकः यः विसर्गः तस्य षत्वम् अपेक्षितं। तस्य षत्वं भवतु, अपि च एकादेशशास्त्रनिमित्तकस्य न षत्वमिति नियमस्य बाधः भवतु। एतदर्थम् एव भ्रातुष्पुत्रः इति पदम् अथवा इति शब्दः कस्कादिगणे पठ्यते। सम्यक्। तर्हि उत्तरपक्षी वदति, न किञ्चित् इतोपि स्पष्टतया बोधयतु भोः, न ज्ञातम् इति चेत्, भोः ध्यानेन शृणोतु। यदि एकादेशशास्त्रनिमित्तकस्य विसर्गस्य षत्वं भवति स्म, चिन्तयतु, एकक्षणाय चिन्तयतु, षत्वं भवति स्म, तर्हि भ्रातुष्पुत्र इति शब्दः षत्वार्थं कस्कादिगणे किमर्थं पठ्यते स्म? न वा? तस्य तत्र पाठः व्यर्थः। तत्र सः किमर्थं पठितः? षत्वं भवतु एतदर्थं पठितः। षत्वं तत्र न भवति, षत्वं तत्र अप्राप्तम् आसीत्, एतदर्थं भ्रातुष्पुत्र इति शब्दः तत्र कस्कादिगणे पठितः। कस्कादिगणश्च अस्माभिः पूर्वं पठितः वा न वा? तत्र षत्वं भवतु, षत्वस्य निषेधः तत्र न प्रवर्तताम् इति एतदर्थं कस्कादिगणे सः पठितः। यदि एकादेशशास्त्रनिमित्तकस्यापि षत्वं भवति स्म, एकादेशशास्त्रनिमित्तकस्य विसर्गस्यापि षत्वं यदि भवति स्म, तर्हि भ्रातुष्पुत्र इति शब्दस्य पाठः तत्र व्यर्थः खलु भवति स्म। तर्हि एतेन एव ज्ञायते यत् एकादेशशास्त्रनिमित्तकस्य विसर्गस्य वस्तुतः षत्वं नास्ति, परन्तु एकं प्रयोगं विहाय, सः च प्रयोगः कः? भ्रातुष्पुत्रः, तत्र षत्वम् अपेक्षितम्। अतः सः शब्दः तत्र निवेशितः, कस्कादिगणे पठितः। तर्हि आचार्यस्य अयं व्यवहारः एव ज्ञापकः भवति। तेन षत्वस्य अभावात् रक्षितुम् एकः भ्रातुष्पुत्र इति शब्दः कस्कादिगणे पठितः, तत्र षत्वं भवतु। तस्यापि षत्वं तेन साधितम्, अपि च तस्य तत्र पाठेन अयमपि सिद्धान्तः तेन रक्षितः, ज्ञापितश्च। कः? यत् एकादेशशास्त्रनिमित्तकस्य विसर्गस्य षत्वं न भवति इति। वा न वा? अतः प्रकृते अयं नियमः सूत्रकारस्य व्यवहारेण एव ज्ञायते यत् एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति। कुतः? कस्कादिषु भ्रातुष्पुत्र शब्दस्य पाठात्। अतः एतेन सर्वत्र नियमनं भवति। षत्वयुक्तः यः प्रयोगः अपेक्षितः भ्रातुष्पुत्रः, सः तत्र कस्कादिगणे पाठात् लभ्यते। अन्यत्र सर्वत्रापि अस्य सिद्धान्तस्य प्रवृत्तिः भवत्येव यत् एकादेशशास्त्रनिमित्तकस्य विसर्गस्य षत्वं न भवति इति। अतः एव मातुः कृपा इत्यत्र यः विसर्गः, तस्य विसर्गस्य षत्वं न भवति इति। किञ्च मातुः कृपा इति नाम एतादृशः अन्यशब्दाः कस्कादिगणे न पठिताः। तत्र तु नाम एतादृश एकादेशनिमित्तकः यत्र विसर्गः लब्धः भवति, तादृशः भ्रातुष्पुत्रः इत्येव तत्र शब्दः पठितः। अतः मातुः कृपा इत्यत्र षत्वं न भवति। विधातुः कृपा
जामातुः तत्र दर्शनम् अथवा जामातुः पातकः किमपि कश्चन प्रयोगः तत्र स्वीकर्तुं शक्यते। तत्र समानानि निमित्तानि इमानि स्युः। अतः तत्र सर्वत्रापि षत्वं न। तर्हि तत्र किमायातं तर्हि एतावता इदमायातं यत् पूर्वान्तवद्भावे सत्यपि क्षन्तव्य पूर्वान्तवद्भावे अप्रत्ययस्य अयं विसर्गः इति स्थितौ लब्धायां सत्यामपि इदुदुपधस्य चाप्रत्ययस्य इत्यनेन षत्वं न भवति। नाम इदुदुपधस्य चाप्रत्ययस्य इत्यस्य सर्वेषु अपि निमित्तेषु सत्सु मातुः कृपा इत्यत्र एकादेशशास्त्रनिमित्तकस्य षत्वं न भवति इति एतेन वचनेन षत्वं वारितं भवति। मातुः कृपा इत्यत्रैव षत्वं भवति। स च अयं सिद्धान्तः भ्रातुष्पुत्रः इत्यत्रापि न प्रवर्तेत यतः कृत्वा तत्र पठितं सः शब्दः तत्र पठितः। तर्हि पश्यन्तु तत्र भ्रातुष्पुत्रः इति एकस्य शब्दस्य कस्कादिगणे पाठस्य पृष्ठे कियान् गूढः सिद्धान्तः सूत्रकारस्य विवक्षितः अस्ति। तञ्च सिद्धान्तम् अवगन्तुं ऋषिरेव समर्थः भवति। अतः तदुत्तरवर्तिभ्यां ऋषिभ्यां कात्यायनपतञ्जलिभ्याम् अस्माकं कृते ऋषेः आचार्यस्य वचनानि इतोपि सरलीकृत्य प्रदत्तानि इत्येव वक्तव्यम्। यद्यपि स्वतः आचार्यस्य वचनानि सरलानि एव, तत्र क्लेशो नास्ति, परन्तु कदाचित् तेषां ऋषीणां भावं तेषां प्रवृत्तिं च अवगन्तुं, शास्त्रप्रवृत्तिं च अवगन्तुम् अस्माकं तत्र अवश्यं कस्यचित् आचार्यस्य अपेक्षा भवत्येव, अन्यथा स्वयं शास्त्रे प्रवेशो न भवति। तञ्च प्रवेशम् अस्माकं कारयति ऋषिः पतञ्जलिः, ऋषिः कात्यायनश्च। तथैव खलु एते सिद्धान्ताः सर्वे स्वीक्रियन्ते। समीचीनम्। तर्हि अयमस्ति कश्चन अत्र विचारः विशिष्टः। एतावता मया सरलैः वचोभिः भवतां पुरतः मातुः कृपा इत्यत्र षत्वं कुतः न भवति, मातुष्कृपा इत्यत्र षत्वं भवति इति अयं विचारः मूलमादाय कृतः। इदानीं वयं कैश्चित् विशिष्टैः विचारैः व्याख्यानम् अपि प्रविशामः, व्याख्याने अपि विचारान् दृष्ट्वा आगच्छामः। नाम एतावता यः विचारः अस्माभिः श्रुतः सः मया किञ्चित् सरलतया लाघवेन च उक्तः। व्याख्यात्रा तत्र भाष्यसम्बद्धाः अथवा अन्यग्रन्थसम्बद्धाः विचाराः अपि वक्ष्यन्ते। वयं तान् विचारान् पश्यन्तः इदानीम् अग्रे विचारेषु प्रविशामः। तर्हि पूर्वं किं पठितं तद् एकवारं पुनः आवर्त्य अग्रे गच्छामः। ननु मातृशब्दात् पञ्चमी एकवचनं ङसिः ऋतुत् इति ऋकारस्य अकारस्य च उकार एकादेशः रपरत्वं मातुरस् इति स्थिते रात्सस्य इति सलोपः मातुः कृपा इत्यत्र षत्वं स्यात्। उर इति एकादेशस्य पूर्वान्तत्वेन अप्रत्ययतया तदवयवरेफस्थानिकविसर्गस्य तत्प्रत्ययावयवत्वाभावात् इति एतावत् तत्र अस्माभिः पठितम्। समीचीनम्। ततः अग्रे आयान्तु। अवगतं विचारमपि बुद्धौ स्थापयन्तु। अत्र ये अतिरिक्तान् विचारान् आगच्छन्ति तानपि शृण्वन्तु। मूलसम्बद्धः विचारः एव यद्यपि सर्वोपि वर्तते तथापि क्वचित् किञ्चित् मूलादतिरिक्तोपि वर्तते, परन्तु तत्सम्बद्धः एव वर्तते। तदपि श्रोतुम् अवगन्तुं च पूर्णतया प्रयासः कर्तव्यः। तथापि नावगम्यते यदि मूलस्य आशयः अवगतश्चेत् पर्याप्तं। गच्छता कालेन स्वतः तत्र स्पष्टता भविष्यति। भवतु नाम किं कथ्यते अग्रे। न च उ इत्यस्य एव एकादेशतया
पूर्वान्तत्वे अपि रेफस्य प्रत्ययावयवत्वमस्ति इति वाच्यम् इदानीं पूर्वपक्षः पुनः अस्ति अत्र। तत्र उच्यते भोः प्रकृते एकादेशः रेफस्य न उ इत्यस्यैव। कुतः? ऋतु उत् इत्यनेन पूर्वपरयोः उ इति भवतु, उर् इति भवतु इति नोक्तम्। उर् इति भवतु इति तु उरण्डपरः इत्यनेन उच्यते। सः आगत्य तत्र रेफं योजयति इति अकल्पनीयामेव काञ्चित् युक्तिं दर्शयन्नस्ति पूर्वपक्षी। तथापि आक्षिप्तवान्, अतः तस्य समाधानं कर्तव्यं खलु। परन्तु आक्षिप्तं किं तत् किल आदौ अवगन्तव्यं। तत्र कथयति न च, पुनः पश्यन्तु, न च उ इत्यस्य एव एकादेशतया पूर्वान्तवत्वे अपि रेफस्य प्रत्ययावयवत्वमस्ति इति वाच्यं। नाम केवलः उ इत्येव पूर्वान्तवद्भावं प्राप्नोति अन्तादिवच्च इत्यनेन रेफस्य तु प्रत्ययावयवत्वं भवत्येव। एवं खलु। यथा पूर्वपरयोः स्थाने उर् इति खलु कृतः। परः कः? स च प्रत्ययस्य अवयवः, तस्य स्थाने ऋ इति जातः। अतः स्थानिवद्भावेन सः इदानीं प्रत्ययावयवत्वमपि भजते एव। कः? रेफः वा न वा? तर्हि तथा यदि, तर्हि तु प्रत्ययावयवत्वेन आदेश क्षन्तव्य इदुतुबुधस्य च प्रत्ययस्य इत्यनेन षत्वस्य प्राप्तिरेव न खलु भवति। एवं खलु। अतः भवता यावत् सिद्धान्तितम् अधुना, अथवा यावत् अधुना मूले अस्माकं कृते मूलमादाय बोधितं तत्सर्वं व्यर्थं खलु इति चेत् तथा न वाच्यं भोः। तत्र उच्यते अग्रे उरण्ड्रपरः इत्यत्र भवता अर्थात् नाम पङ्क्तेः पठनात् पूर्वं कथयामि, सिद्धान्तिपक्षात् पङ्क्तिं वचनं कथयामि। अर्थात् भवता इदं खलु आक्षिप्यते, रेफः अत्र तत्र एकादेशेन अन्तर्भवति। उरण्ड्रपरः इत्यनेन लब्धः रेफः एकादेशेन अन्तर्भवति। एकादेशे तु उकारः एव अन्तर्भवति इति तद् यदा भवता उच्यमानं वर्तते तथा नास्ति भोः। कुतः? तत्र कथ्यते उरण्ड्रपरः इत्यत्र आद्यन्तौ टकितौ इत्यतः अन्तग्रहणानुवृत्तिमङ्गीकृत्य, नाम उरण्डपरः इत्यत्र तत् प्रथमे पादे भवन्ति खलु इमानि सूत्राणि। तत्र आद्यन्तौ टकितौ इत्यतः अन्तग्रहणस्य अनुवृत्तिम् अङ्गीकृत्य, नाम अन्तग्रहणं ततः लभ्यते। क्व? उरण्डपरः इत्यत्र। एवं किल? अङ्गीकृत्य रेफस्य एकादेशान्ततया भाष्ये सिद्धान्तितत्वात्। अर्थात् रेफस्यापि एकादेशान्तता भवति भोः। रेफः अत्र पृथक् नास्ति। अतः एकादेशभूत एव अयं तत्र भवति। रेफोऽपि एकादेशे एव अस्य अन्तर्भावः भवति। तादृशः च अर्थः भाष्ये एवं रीत्या अनुवर्तनम् आदाय उक्तः वर्तते। तादृशः सिद्धान्तः एवं रीत्या तत्र प्रतिपादितः वर्तते इत्यर्थः। एवं खलु। अग्रे उच्यते अतएव च रदाभ्याम् इति सूत्रे तत्र इतोपि युक्तिं दर्शयति। भाष्ये प्रामाण्यं तु दर्शितम्, अन्यां युक्तिं दर्शयति, अथवा अन्यं प्रामाण्यं दर्शयति, अन्यत् प्रामाण्यं दर्शयति। अतएव च रदाभ्यां निष्ठातो पूर्वस्य चलः इति एकं सूत्रं श्रुतप्रायं भवतां स्यात् इति भावयामि। न श्रुतं तर्हि अग्रे पठिष्यते। तदपि कथयति इति सूत्रे थरिचसेठी इति सूत्रे च, थरिचसेठी इत्यपि एकं सूत्रं वर्तते। गुणो भवति वृद्धिर्भवति रेफशिराः गुणवृद्धिसंज्ञको अभिनिवर्तते इति। एवं किल? गुणः भवति वृद्धिः भवति एवमुक्ते सति रेफशिराः गुणवृद्धिसंज्ञकः अभिनिवर्तते इति, नाम अभिनिर्वर्तते इति। अर्थात् गुणः अपि च वृद्धिः यः भवति सः रेफशिरस्कः भवति, नाम रेफम् आदाय प्रवर्तते यदि क्वचित् ऋ वर्णस्य प्रसङ्गः भवति इति क्वचित् भाष्ये तथा उक्तम्। एवं खलु इति भाष्यम्। अग्रे उच्यते उः स्थाने अणः प्रसज्यमानः एव रपरः भवति इति।
नाम ऊः स्थाने यः अण् भवति तस्य अणः प्रसज्यमानः एव रपरः तत्र प्रवर्तते इति। नैव ऊः स्थाने अण् इति, अत्र मम पुस्तके अण् इत्यत्र णकारः हल् नास्ति, सः हल् कर्तव्यः। भवतां बालमनोरमायां स्यात् कदाचित्, अत्र किञ्चित् अण् इति कुर्वन्तु। अधुना क्षन्तव्यः। अधुना पठन्तु। तत्र कथं पङ्क्तिः वर्तते। ऊः स्थाने अण् प्रसज्यमानः, नाम ऊः स्थाने यः अण् प्राप्यमाणः भवति अथवा क्रियते, यस्य प्राप्तिः भवति, प्रसक्तिः भवति, प्रसज्यमानः एव रपरः भवति इति। तस्य स्थाने तस्य यद्विधानं क्रियते तद् रपरः सन् प्रवर्तते। पूर्वभक्तश्च रेफः इति कैयटश्च सङ्गच्छते इति। पूर्वभक्तः नाम तस्य एव अंशविशेषः सः रेफः भवति इति। ऊः स्थाने यः अण् यः रपरः सन् प्रवर्तते तस्य अणः एव भक्तः, नाम तस्य एव अंशविशेषः, तस्मात् पृथक् न भवति इति कैयटश्च सङ्गच्छते। नाम एवं रीत्या भाष्यकारेण कैयटेन च यदुक्तं वर्तते तेषां सिद्धान्तैः अथवा तेषां वचनैः अपि, भाष्यकारस्य वचनेन कैयटस्य वचनेनापि अयं विषयः तत्र स्पष्टः भवति यत् प्रकृते रेफसहितस्य एकादेशः भवति इति। अर्थात् रेफोऽपि तत्र एकादेशे अन्तर्भवति इति। केवलः उ इत्येव एकादेशे अन्तर्भवति इति तु तत्र न भ्रमितव्यं भवता इति पूर्वपक्षिणः समाधानं प्रमाणपूर्वकम् अत्र कृतम्। अतएव अत्र भाष्यप्रामाण्यं कैयटप्रामाण्यं च द्रष्टुं विस्तरेण तु रदाभ्यां निष्ठातो पूर्वस्य च इति सूत्रं थर्चसेटि इति वा सूत्रं तत्र अस्माभिः भवति अवगन्तव्यं सम्यक्। तत्र पुनः आक्षेपः कस्य? पूर्वपक्षिणः। नैव एते आक्षेपाः वस्तुतः नितान्तम् उपकुर्वन्ति, अस्माकं सूत्रस्य इतोपि सूक्ष्मतया परिज्ञानाय साहाय्यं कुर्वन्ति। परन्तु प्रथमतया एव यदि एतान् पूर्वपक्षान् उत्तरपक्ष उपस्थापनपूर्वकं यदि कोऽपि शृणोति तर्हि तु कष्टं भवति। अतः एव मया भवतां सारल्याय सौकर्याय आदौ मूलस्य व्याख्यानं कृतं। मूलं यावच्छक्यं सरलतया बोधितम्। इदानीम् अत्र पूर्वोत्तरपक्षैः अस्माभिः इतोपि दृढतया मूले उक्तः विषयः अस्ति अवगम्यमानः सम्यक्। तत्र कथयति, पुनः आक्षेपते किं न च उर् इत्यस्य परादित्वे। तर्हि तत्र उच्यते किं भोः, भवता पूर्वान्तवद्भावमादाय एतत् सर्वं प्रतिपाद्यमानं वर्तते, अहं कथयामि परादिवद्भावं करोतु। यतः अन्तादिवच्च इत्यनेन पूर्वान्तवद्भाव एव क्रियते इति नास्ति खलु, परादिवद्भावोऽपि तेन क्रियते। योऽयमेकादेशः सः पूर्वस्यान्तवत् स्यात् परस्य पूर्वस्यान्तवत् परस्यादिवत् स्यात् इति खलु तस्य अर्थः। अतः तदिदं यद् पूर्वपक्षिणा उच्यमानं वर्तते तदपि न वक्तव्यं। कुतः? अग्रे पश्यन्तु। आदौ तस्य पक्षं पूर्णतया शृणुमः। व्याख्यायां यदुक्तं वर्तते किं कथयति, न च उर् इत्यस्य परादित्वे अर्थात् परादिवद्भावे सति एवं किल। अग्रे किमुक्तं, प्रत्ययावयवत्वमस्ति इति वाच्यं। परतः कः वर्तते? परतः तु अस् इत्यस्य अ अस्ति खलु, सः प्रत्ययस्य अवयवभूत एव किल। अतः परादिवद्भावेन अ इत्यस्य आदिवद्भावेन यदि आदिवद्भावेन अयम् उर् इति यदि कल्प्यते केन परादिवद्भावेन तर्हि तु प्रत्ययत्वम् अस्य लभ्यते एव। प्रत्ययत्वं यदि लब्धं तर्हि तु इदुदुपधस्य च अप्रत्ययस्य इत्यस्य प्रवृत्तिरेव अत्र न भविष्यति। एवं खलु। नाम एवमपि न वक्तव्यम् इति यदि भवान् परादिवद्भावयुक्तिं प्रदर्शयति तथापि न वक्तव्यं। कुतः? तत्र कथयति, मातृ अस् इत्यस्यां दशायां
इत्यस्यां दशायां हि सकारसन्निधौ अकारस्य नाम सकारस्य सविधे एव यः अकारः वर्तते प्रत्ययत्वाभावेन तस्य युक्तिः सन्तुष्टिः क्रियमाणा अस्ति किं प्रत्ययत्वाभावेन तत्स्थाने भवन् उर् आदेशः प्रत्ययत्वं न भजते भोः नाम कयोः स्थाने भवता कयोः स्थाने अत्र उर् इति एकादेशः कृतः ऋकार अकारयोः स्थाने खलु उर् इति एकादेशः क्रियते न तु ऋ अस् अनयोः स्थाने एकादेशः क्रियते वा न वा अतः प्रकृते अस् इत्यस्य अकारस्य भवता एकादेशः कृतः पूर्वेण वर्णेन सह मेलयित्वा अतः ऋ अनयोः स्थाने एकादेशः कृतः किम् अस् इत्यस्य विद्यमानः यः अ अस्ति नाम सकारसन्निधौ अर्थात् सकारस्य समीपे यः अ अस्ति अस् इत्यत्र सकारात् पूर्वं यः अ अस्ति इत्यर्थः किं सः प्रत्ययः अस्ति वा वदतु वदतु सः प्रत्ययः अस्ति वा न सः न प्रत्ययः प्रत्ययः कः प्रत्ययः तु अस् अस्ति प्रत्ययस्य एकदेशः किं प्रत्ययत्वेन व्यवहर्तुं शक्यते वा न खलु तथा कथम् अस् इत्यस्य प्रत्ययत्वं वर्तते अतः तत्र उच्यते प्रत्ययत्वाभावेन तत्स्थाने भवन् उर् अतः तस्य स्थाने यः जातः अस्ति उर् अर्थात् पूर्वपरयोः स्थाने यः जातः अस्ति उर् तत्र अस् इति प्रत्ययस्य केवलः अ अस्ति सः तु न प्रत्ययः उर् इति आदेशः प्रत्ययत्वं न भजते तस्य तु प्रत्ययत्वमेव नास्ति भोः कुतः अग्रे कथ्यते प्रत्ययत्वस्य समुदायनिवेशितत्वात् निवेशित्वात् इति एवं खलु प्रत्ययत्वस्य समुदायनिवेशित्वात् नाम प्रत्ययत्वं नाम किम् समग्रस्य समुदायस्य परिगणनेन प्रत्ययः सिद्ध्यति अर्थात् अस अस् इत्यस्य प्रत्यय संज्ञा कृता वर्तते केन स्वौजसमौढषष्ठाभ्याम् इत्यादिना सूत्रेण तत्र प्रत्ययः इति अनुवर्तते न च न स्वौजसमौढ इत्यनेन तु विधानं कृतं वर्तते प्रत्ययसंज्ञा तस्य प्रत्ययः इति अधिकारेण सिद्ध्यति एवं खलु अतः ङस् अर्थात् अस् इति यः यदवशिष्यते तस्य प्रत्ययविधानं तस्य प्रत्ययत्वं वर्तते तस्मिन् प्रत्ययत्वं वर्तते अस् इत्यस्य केवलः यः तस्मिन् प्रत्ययत्वं नास्ति समीचीनं तत्र उच्यते यस्तु कृते उरादेशे अवशिष्टः सकारः नाम उरादेशं कृत्वा नाम उर् इति एकादेशं कृत्वा यः सकारः अवशिष्टः वर्तते स तु लुप्त एव सः तु तत्र नास्ति तस्य लोपः केन कृतः तस्य लोपः रात्सस्य इत्यनेन कृतः एवं खलु अतः प्रकृते भवता परादित्वभावेन तत्र या युक्तिः एषा प्रदर्श्यमाना अस्ति यत् भोः परादित्वभावमाश्रित्य प्रकृते इदुदुपधस्य च प्रत्ययस्य इत्यनेन षत्वं वारयितुं शक्यते मातुः कृपा इति सा युक्तिः भवतः न युज्यते एवं खलु तस्यां युक्त्यां तत्र प्राबल्यं नास्ति इति तर्हि तत्र उच्यते पुनः तस्य किञ्चित् कालाय तस्य वचनं श्रूयते अस्तु तत्र उच्यते अस्तु वा परादित्वेन उर् इत्यस्य प्रत्ययत्वं कथञ्चित् भवान् परादिवद्भावेन उर् इत्यस्य प्रत्ययत्वं प्रतिपादयतु तथापि तस्य पूर्वान्तवत्वात् अप्रत्ययत्वात् तद्विसर्गस्य षत्वम् अप्रत्यूहम् इति यदि भवान् तत्र परादित्वेन उर् इत्यस्य प्रत्ययत्वं प्रतिपादयति तथापि तस्य पूर्वान्तवद्भावस्तु भवत्येव खलु पूर्वान्तत्वात् अप्रत्ययत्वात् पूर्वान्तवद्भावात् तस्य अप्रत्ययत्वं लभ्यते खलु तर्हि तस्य प्रत्ययस्य षत्वं यद् वर्तते तद् अप्रत्यूहं वर्तते प्रत्यूहम् अर्थात् विघ्नं
अप्रत्यूहं निर्विघ्नम् इत्यर्थः। तथापि तस्य षत्वं भवत्येव खलु, यतः अन्तादिवच्च इत्यनेन तु उभयं क्रियते। पूर्वान्तवद्भावोऽपि क्रियते, परादिवद्भावोऽपि क्रियते। अतः एकस्मै क्षणाय परादिवद्भावयुक्त्या षत्वनिवृत्तिः यदि भवतः अस्माभिः क्रियते मिथ्यारूपेण वा अङ्गीकुर्मः यदि, तर्हि अपि प्रकृते भावस्य तु निवृत्तिः न जाता खलु। सा तु पूर्वान्तवद्भावस्तु तिष्ठत्येव, भवत्येव। अतः पूर्वान्तवद्भावे सति तु प्रकृते षत्वम् अप्रत्यूहमेव स्यात्, अर्थात् निर्विघ्नम् एव स्यात्। अतः कथं वा वारणीयम्? अतः वक्तव्यम् एकादेशशास्त्रनिमित्तकस्य न षत्वम् इति। सन्ति अत्र अन्येपि एतादृशाः रोचकाः पूर्वपक्षाः। तान् पक्षान् वयम् अग्रिमपाठे पठिष्यामः। अद्य तावत् एतावन्तं विषयमेव अत्र पठित्वा अत्रैव उपसंहरामः। एतावन्तं विषयं दृढतया भवन्तः पठित्वा अग्रिमविचाराणां श्रवणाय सज्जाः भवन्ति यदि, तर्हि नूनमेव अयं विचारः पूर्णतया बुद्धिगतः भविष्यति। अत्रैव मङ्गलम्। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च विसर्गसन्धिप्रकरणस्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नतामगात्।